साकं श्रीयान् विचारान् प्रकटयन्ति। अद्य मन् की बात् कार्यक्रमस्य सप्तचत्वारिंशत्तमं संस्करणम् दूरदर्शन आकाशवाण्या सर्वाभिर्वाहिनीभिः प्रातः एकादशवादने प्रसारणं भविष्यति। जम्मूकश्मीरे पवित्र अमरनाथयात्रा अद्य सम्पूर्णता नेति। वर्षेऽस्मिन् चतुरशीत्यधिकद्विलक्षश्रद्धालवः पवित्रयात्रायाः समापनम् अकुर्वन्। षष्ठीदिनात्मिका इयं यात्रा जून् अष्टाविंशत्यां समारब्धा आसीत्। अधुना क्रीडायाः वार्ता। अष्टादश एशियास्पर्धासु तेजेन्द्रपालसिंहेन गोलक्षेपणप्रतियोगितायां स्वर्णपदकं विजितम्। स्कोशक्रीडायामपि कांस्यपदकत्रयं प्राप्तम्। भारतस्य पदकतालिकायां सप्तसुवर्णपदकानि अधुनावधि। सन्दर्भेऽस्मिन् सर्वेभ्यः कृतिक्रीडकेभ्यः साधुवादान् विज्ञापयन्, देशस्य युवान इतोपि विविधक्रीडासु अभ्यासेन अग्रेसरन्तु इति खेलमन्त्रिभिः उद्घोषितं वर्तते। वेस्ट् इण्डीस् भारतयोर्मध्ये 20-20 क्रिकेट् स्पर्धामालायाः तृतीया अन्त्या च स्पर्धा अद्य चेन्नैनगरे भविष्यति। भारतेन प्रागेव स्पर्धामालयं विहितं वर्तते। अद्य सर्वेऽपि स्वस्वकार्याणि सम्पाद्य क्रियायाः आनन्दम् अनुभवन्तु इति विराट् कोहलि महोदय अभिप्रायं प्रकटितवान्। अधुना वातावरणवार्ताः। वातावरणविभागैः सम्भाव्यते यत् उत्तरभारतस्य कतिचन राज्येषु श्व आरभ्य झञ्झावातेन सह प्रबालवर्षा भविष्यति। श्व आरभ्य बहिर्गन्तुम् अवकाशः न लभ्येत, अतः सर्वाणि कार्याणि अद्य यथाशीघ्रं समापयन्तु इति सूचितं वर्तते। एतेषु दिवसेषु यानानां संख्या न्यूना भविष्यति, नौका एव आधिक्येन दृश्येर। सर्वान्तिमम् इदं संसूच्यते यत् दूरदर्शने डीडी न्यूस् मध्ये प्रतिरविवासरं मध्याह्ने 1:30 संस्कृत समाचारस्य प्रसारणं भवति। अतः भवन्तो यथासमयं स्वस्वगृहेषु उपविश्य एतत् श्रोतुं द्रष्टुं च शक्नुवन्ति। धन्यवादः।